श्री राघवेंद्र कवचम कवचम श्री राघवेंद्रस्य यतीन्द्रस्य महात्मनः वक्ष्यामि गुरुवर्यस्य वाञ्छितार्थप्रदायकं ऋषिरस्यार्पणाचार्यः छन्दोनुष्टुप् प्रकीर्तितं देवता श्री राघवेंद्र गुरुरिष्टार्थसिद्धये अष्टोत्तरशतं जप्यं भक्तियुक्तेन चेतसा उद्यत प्रद्योतनद्योत धर्मकूर्मासने स्थितं खद्योतनद्योत धर्मकूर्मासने स्थितं धृतकाषायवसनं तुलसीहारवक्षसं दोदण्डविलसदृण्डकमण्डलविराजितम् अभयज्ञानमुद्राक्षमाला लोलकराम्बुजं योगीन्द्रवन्दापादाब्जं राघवेन्द्रगुरुं भजे शिरो रक्षतु मे नित्यं राघवेन्द्रोऽखिलेष्टदः पापाद्रिपाटने वज्रः केशान् रक्षतु मे सदा क्षमा सुरगणाधीशो मुखं रक्षतु मे गुरुः हरिसेवा सर्व सम्पत्फलं ममावतु देवस्वभावोऽवतु मे दृशौ तत्त्वप्रदर्शकः इष्टप्रदाने कल्पद्रुः श्रोत्रे श्रुत्यर्थबोधकः भव्यस्वरूपो मे नासां जिह्नां मे वतु भव्यकृत् आस्यं रक्षतु मे दुःखतूलसङ्गाग्रचर्यकः सुखधैर्यादिसुगुणो भ्रुवौ मव सदावतु वोष्ठौ रक्षतु मे सर्वग्रहनिग्रहशक्तिमान् उपप्लवोददे सेतुर्दन्तान् रक्षतु मे सदा निरस्तदोषो मे पातु कपोलौ सर्वपालकः निरवध्यमहावेशः कण्ठं मे वतु सर्वदा कर्णमूले तु प्रत्यर्ति मूकत्वाकरवाङ्गम परवादिजये पातु हस्तौ सतत्ववादकृत् करौ रक्षतु मे विद्वत् परिज्ञेयविशेषवान् वाग्वैखरी भव्यशेषजयी वक्षस्थलं मम सती सन्तानसम्पत्ति भक्तिज्ञानादिवृद्धिकृत् स्तनौ रक्षतु मे नित्यं शरीरावध्यहानिकृत् पुण्यवर्धन पादाब्जाभिषेक जलसञ्चयः नाभिं रक्षतु मे पार्श्वौ दुनदीतुल्यसद्गुणः पृष्ठं रक्षतु मे नित्यं तापत्रयविनाशकृत् कष्टिं मे रक्षतु सदा वन्दा सत्पुत्रदायकः जगनं मे वतु सदा व्यङ्गस्वङ्गसमृद्धिकृत् गुह्यं रक्षतु मे पापग्रहारिष्टविनाशकृत् भक्तागविध्वंसकर निजमूर्तिप्रदर्शकः मूर्तिमान् पातु मे रोमं राघवेन्द्रो जगद्गुरुः सर्वतन्त्रोऽसौ जानुनी मे सदावतु जङ्गे रक्षतु मे नित्यं श्रीमध्वमतवर्धनः विजयीन्द्रकराब्जोत्सुधीन्द्रवरपुत्रकः गुल्फौ श्रीराघवेन्द्रौ मे यतिराट् सर्वदावतु पादौ रक्षतु मे सर्वभयहरि कृपानिधिः ज्ञानभक्तिसुपुत्रार्युर्यशः श्रीपुण्यवर्धनः करपादाङ्गुली सर्वा ममावतु जगद्गुरुः प्रतिवादिजयस्वान्तभेदजिष्णादरो गुरुः नकानवतु मे सर्वान् सर्वशास्त्रविशारदः अपरोक्षीकृतश्रीशः प्राच्यां दिशि सदावतु स दक्षिणे चावातु मां समुपेक्षितभावजः अपेक्षितप्रदाता च प्रतीक्षामवतु प्रभुः दया दक्षिण्यवैराग्य वाक्पाटवमुखाङ्कितः सदोदीक्षामवतु मां शापानुग्रहशक्तिमान् निखिलेन्द्रियदोषज्ञो महानुग्रह कुद्गुरुः अधश्चोर्वं चावतु मामाष्टाचरमनुदिनम् आत्मात् मीयागरान् शीघ्रो मां रक्षतु विधिच्छु च चतुर्णां च प्रमर्तानां दाता प्रातः सदावतु सङ्गामेवतु मा नित्यं तत्त्ववित् सर्वसौख्यकृत् मध्याह्ने गम्यमहिमा मां रक्षतु महायशाः मृतपोतप्राणदाता सायाह्ने मां सदावतु वेदिस्तपुरुषोज्जीवी निशीते पातु मां गुरु वह्निस्तमालिकोद्घर्ता वह्निता पात्सदावतु समग्रटीकाव्याख्याता गुरुर्मे विषयेवतु कान्तारेवतु मां नित्यं भाट्टसङ्ग्रह गुरुः सुधा परिमलोद्वर्ता स्वच्छन्दस्तु सदावतु राजचोरविषव्याधियादो वन्यमृगादिभिः अपस्मारापहर्ता नः शास्त्रवित् सर्वदावतु गतो सर्वत्र मां पातु उपनिषदर्थ
कृद्गुरुः ऋग्याख्यानकृदाचार्यः स्थितौ रक्षतु मां सदा मन्त्रालयनिवासी मां जाग्रत्काले सदावतु न्यायमुक्तावलीकर्ता स्वप्ने रक्षतु मां सदा मां पातु चन्द्रिकाव्याख्याकर्ता सुप्तौ हि तत्त्वकृत् सुतन्त्रदीपिकाकर्ता मुक्तौ रक्षतु मां गुरु गीतार्थसङ्ग्रहकर सदा रक्षतु मां गुरु श्रीमध्वमत दुग्धाब्धि चन्द्रोऽवतु सदा नगः इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं य इदं पठते नित्यं नियमेन समाहितः अदृष्टिः पूर्णदृष्टिः स्यादेडमुकोऽपि वाक्पतिः पूर्णायुः पूर्णसम्पत्तिः भक्तिज्ञानाभिवृद्धिकृत् पीत्वा वारि नरो येन कवचेनाभिमन्त्रितं जहाति कुक्षिगान् रोगान् गुरुवर्यप्रसादतः प्रदक्षिण नमस्कारान् गुरोर्वृन्दावनस्य यः करोति परया भक्त्या तदेतत् कवचं पठन् पुङ्गः कूनिश्च पौगण्डः पूर्णाङ्गो जायते ध्रुवं शेषाश्च कुष्ठपूर्वाश्च नश्यान्त्यामरय राशयः अष्टाक्षरेण मन्त्रेण स्तोत्रेण कवचेन च वृन्दावने सन्निहितमभिषिच्य यथाविधि यन्त्रे मन्त्राक्षरराम्याष्टौ विलिख्यात्र प्रतिष्ठितं षोडशैरुपचारैश्च सम्पूज्य त्रिजगद्गुरुम् अष्टोत्तर शताख्याभिरर्चयेत् कुसुमादिभिः फलैश्च विविधैरेव गुरोरर्चां प्रकुर्वतः नामश्रवणमात्रेण गुरुवर्यप्रसादतः भूतप्रेषपिशाचाद्याः विद्रवन्ति दिशो दश पठेदेतत्त्रिकं नित्यं गुरोर्वृन्दावनान्तिके दीपं संयोज्य विद्यावान् सभासु विजयी भवेत् राजचोरमहाव्याघ्र सर्पणक्रादिपीडनात् कवचस्य प्रभावेन भयं तस्य न जायते सोमसूर्योपरागादिकाले वृन्दावनान्तिके कवचादित्रिकं पुण्यमप्पाणाचार्यदर्शितं जपेद्यः सधनं पुत्रान् भार्यां च सुमनोरमां ज्ञानं भक्तिं च वैराग्यं भुक्तिं मुक्तिं च शाश्वतीं सम्प्राप्य मोदते नित्यं गुरुवर्यप्रसादतः इति श्रीमद् अपन्नाचार्या विरचितं श्रीराघवेन्द्रकवचं सम्पूर्णम्।